ஓம் ஸ்ரீம் ஓம்ீம் க்ளீம் க்ளங்க வரவரம் ஐம் ஸ்ரீம் ஸ்ரீம்ீமா நமவாயம் ஓம் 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 ஸ்ரீ குரு நம மொதலேணுகோபாலயோம் சாம் மம் ஜா ஓம்ராம்ங் ஓம் ஓம் நமவாய் வேணுதா நம ஓம் ஸ்ரீ ஐந்திரௌம் ஸ்ரீவத்தலீதேவன் ஓம் ஹ்ரீம் ரூம் ஹ்ரீம் ரூம் விஷ்ணுத்தையே நம कमलाल श्रीमेरुचक्रमा नमः श्रीमात्रे नम ॐ श्रीं गणेशाय नम ॐ गणपतये नमः ॐ गणपतये नमः ॐ ओं गङ्गं गणपतये नमः ॐ श्रीगणेशाय नमः श्रीगणेश ऋणविमोचनस्तोत्रम् श्रीगुरु ऋणविमोचनमहागणपतिस्तोत्रमद्य गरिष्ये नमः स्मरामि देवजेमेजम् वक्रतुम् महाबलम् षडक्षरम् कृपा सिन्धुम् नमामि ऋणमुक्तये एकाक्षरम् ह्येकदन्तम् एकम् ब्रह्म सनातनम् एकमेव द्वितीयम् च नमामि ऋणमुक्तये महागणपतिम् देवम् महासत्त्वम् महाबलम् महाविघ्नहरम् शम्भो नमामि ऋणमुक्तये कृष्णाम्बरम् कृष्णवर्णम् प्रोष्ना कृष्णगन्धानुलेपनम् कृष्णसर्पोपवीतम् च नमामि ऋणमुक्तये रक्ताम्बरम् रक्तवर्णम् रक्तगन्धानुलेपनम् रक्तपुष्पप्रियम् देवम् नमामि ऋणमुक्तये पीताम्बरम् पीतवर्णम् पीतगन्धानुलेपनम् पीतपुष्पप्रियम् देवम् नमामि ऋणमुक्तये धूम्राम्बरम् धूम्रवर्णम् धूम्रगन्धानुलेपनम् होमधूप होमधोमप्रियम् देवम् नमामि ऋणमुक्तये फालनेत्रम् फालचन्द्रम् पाशाङ्कुशधरम् विभुम् चामरालङ्कृतम् देवम् नमामि ऋणमुक्तये इदम् तृणहरम् स्तोत्रम् स्तोत्रम् इदम् पृणहरम् स्तोत्रम् सन्ध्यायाम् यः पटेन्नरः षण्मासाभ्यन्तरेणैव ऋणमुक्तो भविष्यति इति ऋणविमोचनमहागणपतिस्तोत्रम् सम्पूर्णम् ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं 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 गं गणपतये नमः दारिद्र्यदहनम् गणपतिस्तोत्रम् ओ सुवर्णवन्नसुन्दरं शितैकदन्तबन्धुरम् गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम् चतुर्भुजं त्रिलोचनम् भुजङ्गमोपवीतिनम् प्रफुल्लवारिजासनम् भजामि सिन्धुराननम् किरीटहारकुन्दलम् प्रदीप्तबाहुभूषणम् प्रचण्डरत्नकङ्कणम् प्रशोभितम् ग्रियष्टिकम् प्रभात सूर्यसुन्दरम् बरद्वयप्रधारिणम् सरल सरल प्रशोभितङ्गि पङ्कजम् सुवर्णदण्ड मण्डित प्रचण्ड चारु चामरम् गृह प्रतिर्न सुन्दरम् युगक्षणम् प्रमोदितम् कवीन्द्रचित्तरञ्जकम् महाविपत्तिभञ्जकम् षडक्षरस्वरूपिणम् भजेद् विरिञ्चि विष्णु वन्दितम् विरूपलोचनस्तुतिम् गिरेश दर्शनेच्छया समर्पितम् पराशय निरन्तरम् सुरासुरै स्वपुत्र वामलोचनै महाम महाम छेष्टमिष्ट कर्म कर्म जामि तुन्दिलम् मदौघलुब्धचञ्चलार्कमङ्गुगुञ्जितारवम् प्रबुद्धचित्तरञ्जकम् प्रमोदकन्नचालकम् अनन्यभक्तिमानवम् प्रचण्डमुक्तिदायकम् न मामि नित्यमादरेण वक्रतुण्डनायकम् दारिद्र्यविद्रावणमासु कामदम् श्रोस्तोत्रम् पठेदे तद तधत्तदज तदज श्रमादरात् पुत्रीकलत्र स्वजनेषु मैत्री पुमान्मवेदेकवरप्रसादात् इति श्रीमच्छङ्कराचार्यविरचितम् श्रीगणपति स्तोत्रम् दारिद्र्यदहना स्तोत्रम् सम्पूर्णम् ॐ श्रीगणेशाय नमः ॐ श्रीगणेशाय नमः हि भान् भानुविनायकस्तोत्रम् ओ नमस्ते अरुण नमस्ते गणनाधाय तेजसम्पतये नमः अनामयाय देवेश आत्मनेते नमो नमः ब्रह्मणाम् पतये तुभ्यम् जीवानाम् पतये नमः पापुवाहनगायैव सप्ताश्वाय नमो नमः स्वानन्दवासिने तुभ्यम् सौरलोकनिवासिने चतुर्भुजधरायैव सहस्रकिरणाय च हृद्धिबुद्धिवदे तुभ्यम् सञ्ज्ञानाधायते नमः विघ्नहन्त्रे तमोहन्त्रे हे रम्बाय नमो नमः अनन्तविभवायैव नामरूप नामरूपप्रधारिणे मायाचालकधर्वेशाः सर्वपूज्याय ते नमः ग्रहराजाय दीप्तीनाम् दीप्तिदाय यशस्विने गणेशाय परेशाय विघ्नेशाय नमो नमः विवस्वते भानवे ते रमये ज्योतिषाम्बते लम्बोदरैकदन्ताय महोत्ताम् महोत्कटाय ते नमः यः सूर्यो विकटा विकटः सोऽपि न भेदो दृश्यते कदा भक्तिम् देहि गजास्य त्वम् त्वदीयाम् मे नमो नमः किं स्तौमि त्वाम् गण्याधीश योगाकारस्वरूपिणम् चतुर्धाभज्य स्वात्मानम् खेलसि त्वम् न संशयः एवम् स्वस्य स्तुतिम् श्रुत्वा विकटो रूपमादधे वामाङ्गे सञ्यायुक्तम् गजवक्त्रादिजिह्णितम् तम् दृष्ट्वा प्रणनामाधानूर्वर्भमन्वितः तम् जगादगणाधीतो वरम् वृणुदीक्षितम् त्वया कृतमिदम् स्तोत्रम् सर्वसिद्धिप्रदायकम् भविष्यति न सन्देहश्चित् चिन्तितम् स लभेत् लभेत् परम् वृणुयाद्वा जपेद्वापि तस्य किञ्चिन्न दुर्लभम् भविष्यति महापक्षिन् महामम सन्तोषकारकम् इति श्रीमन् मुद्गले महापुराणे षष्ठे कण्डे अरुणकृत दीभानुविक्रयस्तोत्रम् सम्पूर्णम् ओ श्रीगणनाथस्तोत्रम् अज्जगरिष्ये नमः नमस्ते जननाथाय ब्रह्मरु ब्रह्मणि ब्रह्मरूपिणि अनाधानाम् प्रदप्रणादाय विघ्नेशाय नमो नमः ज्येष्ठराजाय देवाय देवदेवेश मूर्तये अनादये परेशाय चादिपूज्याय ते नमः सर्वपूज्याय सर्वेषाम् सर्वरूपाय ते नमः सर्वादये परब्रह्मन् सर्वेशाय नमो नमः गजाकारस्वरूपाय गजाकारमयायते गजमस्तकधाराय गजेशाय नमो नमः आदिमध्यन्तभावाय स्वानन्दपतये नमः आदिमध्यन्तहीनाय त्वादि त्वादिमध्यन्त सिद्धिबुद्धिप्रदात्रे चासिद्धिबुद्धिविहारिणे सिद्धिबुद्धिमयायैव ब्रह्मेशाय नमः शिवाय शक्तये चैव विष्णवे भानुरूपिणे मायिनाम् माययानादा मोहदाय नमोन्नमः किं स्तौमि त्वाम् यत्र वेदाय वेदादयोपरे योगिनः शान्तिमापन्ना अतः स्वाम् रक्षमाम् गर्भदुःखात्वम् त्वामेव शरणागतम् जन्मृत्युविहीनम् वै कुरुष्व ते पदप्रियम् इति श्रीमन्मुद्गले महापुराणे नवमकण्डे श्रीगणनादस्तोत्रम् सम्पोर्णम् ओम् गणपतये नमः श्रीमयूरेशस्तु ओम् गं गणपतये नमः देवर्षयऊतुः नमस्ते चिविवाहाय मयूरध्वजधारिणे मयूरेश्वरनाम्नेवै गणेशाय नमो नमः अनाथानाम् प्रणाधाय गताहङ्कारिणाम् वचे मायाप्रचालकायैव विघ्नेशाय नमो नमः सर्वानन्दप्रदात्रे ते सदा स्वानन्दवासिने स्वस्वधर्मरतानाम् च पालकाय नमो नमः अनादये वरे परेशाय दैत्यदानवमद्दिने विधर्मस्वस्तस्वभावानाम् अत्रे विकटते नमः शिवपुत्राय सर्वेषाम् मात्रे पित्रे नमो नमः पार्वती नन्दनायैव चन्दाग्रज नमो ना नमः नानावताररूपैस्तु विश्वसंस्ताकरायते काश्यपाय नमस्तुभ्यम् शेषपुत्राय ते नमः सिन्धुहन्त्रे चहवेरम्बाय परशुधराय ते देवदेवेशपालाय ब्रह्मणाम् पतये नमः योगेशाय सुशान्तिभ्यम्भहः शान्तिदात्रे कृपालवे अनन्ताननो बाहोते अनन्तोदरनमो नमः अनन्तविभवायैव चित्तवृत्तिप्रचालक सर्ववृत्थाय सर्वेषाम् पूज्याय ते नमो नमः अर्वादिपूज्यरूपाय ज्येष्ठराजाय ते नमः गणानाम् बतये चैव सिद्धिबुद्धिवराय च किंस्तुमस्त्वाम् मयूरे चा यत्र वेदादयः प्रभो योगेन शान्तिमापन्नातो न मामहे वयम् येन तुष्टो भव स्वामिम् दयाघन प्रवर्तक त्वदीयाङ्गसमुद्भूता रक्षरो नित्यदा प्रभो एवम् स्तुत्वा प्रणेमुस्तम् ततो देवो परावरान् परावरान्मृणुत वृणुत देवेश मुनिविश्चा समन्विता भवत्कृतमिदम् स्तोत्रम् सर्वसिद्धिप्रदायकम् भविष्यति महाभागा मम प्रीतिविवर्धनम् यः पणे यः पटे सृणुयाद्यापि द्वापि यः पटे श्रृणुयाद्वापि श्रावयेच्छलभक् लभे लभक्पजा भुक्तिम् मुक्तिम् मदीयन्तो नरो भक्तिम् न संशयः इति श्रीमन्मुद्गले महापुराणे षष्ठे खण्डे कण्डे श्रीमयूरेशस्तुतिः सम्पूर्णम् ॐ श्री ॐ गं गणपतये नमः ॐ गं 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 गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः गणेशनामाष्टकम् श्रीविष्णुरुवाच गणेशमेकदन्तम् च हेरम्भम् विघ्ननायकम् लम्बोदरम् शूर्पगन्नम् गजवत्रम् गुहाग्रजम् नामाष्टार्दम् च पुत्रस्य कृणुमातर्हरप्रिये स्तोत्राणाम् सारभूतम् च सर्वविघ्नहरम् परम् ज्ञानार्दवाचकोगश्च नश्च वाचकोगश्च नश्च निर्वाणवाचकः तयोरीशम् परम् ब्रह्मा गणेशम् प्रणमाम्यहम् एकशब्दः बलवाचकः बलम् प्रधानम् सर्वस्य स्मादेकदन्तम् ममाम्यहम् दीनार्दवाचको येश्च र येश्च येश्चरम् येश्चरम् येश्चरम्बः पालकवाचकः दीनानाम् परिपालकम् हे प्रणमाम्यहम् विपत्तिवाचको विघ्ननायकः खण्डनार्दकः विपत्सन्विपत्खण्डनकारकम् नमामि विघ्ननायकम् विष्णुदन्तश्च नैवेद्यैः रश्य नैवेद्यैर्यस्य लम्बोदरम् पुरा इत्रा दत्तैश्च विविदैर्बन्धे लम्बोदरम् च तम् ऊर्पाकारौ च यत्कन्दौ विघ्नवारणकारणौ सम्पदौ ज्ञानरूपौ च दूपकन्नम् नमाम् जघम् विष्णुप्रसाप्रसादपुष्पम् च यन्मोऽ मुनिमुनिदत्तकम् तम् गजेन्द्रवत्रयुक्तम् गजवत्रम् नमाम् जघम् गुहस्याग्रे च जातोय जातो अयमाविर्भूतो जातो हरालये वन्दे गुहाग्रजम् देवम् सर्वदेवाग्रपूजितम् एतन्नामास्तकम् श्रोत्रम् नानार्दसंयुतम् शुभम् त्रिसन्ध्यम् जःपटे नित्यम् स सुखी सर्वतो जये ततो विग्रह पलायन्ते वैनते याजद्धोरगाः या वै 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 वैनतेयजद्धोरगाः गणेश्वरप्रसादेन महाज्ञानी भवे ध्रुवम् पुत्रार्थे लभते पुत्रम् भार्यार्थे विपुलाम् श्रियम् महाजडः कवीन्द्रश्च विद्यावांश्च भवे ध्रुवम् इति श्रीब्रह्मवैवत्ये गणपतिकण्ठे विष्णोपदिष्टम् श्रीगणेशनामाष्टकम् सम्पूर्णम् ओम् गम् गण गणेशाय नमः ॐ गम् गणपतये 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 नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः ॐ गं गणपतये नमः मनोरथसिद्धिप्रदगणेशस्तोत्रम् छन्द उवाच नमस्ते योगरूपाय सम्प्रज्ञानशरीरिणे असम्प्रज्ञानमूर्ने चेत्तयोर्योगमयाय मयाय च वामांग रूपाते सिद्धे सर्वप्रधा प्रभो भ्रांति धारक रूपा बुद्धिस्ते दक्षिणांग के माया सिद्धि तथा देवो मायिको बुद्धि संयिता संयिता तयो योगे गणेशाना नमोस्तु ते जगद्रूपो गकारो ब्रह्मवाचक तयो योगे गणपो नाम तोभ्यम नमो नमः चतुर्वदम् जगत्सर्वम् ब्रह्म तत्र तदात्मकम् अस्ताश्चत्वार एवम् ते चतुर्वजनमोऽस्तु स्वसंवेद्यम् च यद्ब्रह्म तत्र खेलकरो भवान् तेन स्वानन्दवासी त्वम् स्वानन्दवतये नमः द्वन्द्वम् चरसि भक्तानाम् तेषाम् हृदि समाश्रितः चौरवत्तेन ते भू अभूद्वैः मूषको वाहनम् प्रभो जगति ब्रह्मणि स्थित्वा भोगान् भुम् भोगान् भुङ्क्षी भोगान्भुङ् भो भो स्वयोगकः जगद्दे ब्रह्मभिष्टेन प्रेषितम् ज्ञायतेन च कौरवद्भोगकर्तात्वम् तेन ते वाहनम् परम् मूषका मूषकारूढो हेरम्बाय नमो नमः किंस्तौ मि त्वाम् गणगणादीश योगशान्तिदरम् परम् वेदादयो ययोः कान्तिमतो देवम् देवं माम् जगम् इति स्तोत्रम् समाकर्णा गणेशस्तमुवाच वचः वरम् गृणु महाभागा दास्यामि दुर्लभम् जपि मया कृतमिदम् स्तोत्रम् योगशान्तिप्रदम् भवेत् मयि भक्तिकरम् स्कन्द सर्वसिद्धिप्रदम् तथा यम् यमेच्छसि तम् तम् वैदास्यामि स्तोत्रयन्त्रितः पटते कुण्डते नित्यम् कार्तिकेयविशेषतः श्रीमुद्गलपुराणे मनोरथसिद्धिप्रदम् नाम गणेशस्तोत्रम् सम्पोर्णम् ॐ गम् गणपतये नमः ॐ सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजिगन्निगाय नमः लम्बोदराय नमः चिन्तामणे गणपतये नमः हे गणपतिमङ्गलास्तकम् गजाननाय गाङ्गेया सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायस्तु मङ्गलम् नागयज्ञोपवेताय नत विघ्नविनाशिनि नन्द्यादिगणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय चेन्द्रादि वञ्जिताय चिदात्मरे ईशानप्रेमपात्राय चेष्टदायास्तु मङ्गलम् सुमुखाय सुसुण्ढाव्रोक्षिप्रक्षिप्तामृतघटाय च सुरबृन्दनिषेव्याया सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्द्रविलसन्मत्तमस्तकाय च चरणावनतानद्धातारणायास्तु मङ्गलम् वक्रतुण्डाय वटदेवञ्जाय वरदाय च विरूपार्चसूता विरूपार्चसुतायास्तु विघ्ननाशाय मङ्गलम् प्रमोदामोदरूपाया सिद्धिविज्ञानरूपिणी प्रकृष्टपापनाशाय बलदायाश्रुमङ्गलम् मङ्गलम् गणनाथाय मङ्गलम् हरसूनवे मङ्गलम् विघ्नराजाय विघ्नहार्ते श्रुमङ्गलम् श्लोकाश्रकमिदम् पुण्यम् मङ्गलप्रदमादरात् पठितव्यम् प्रयत्नेन सर्वविघ्ननिवृत्तये इति श्रीगणपतिमङ्गलाष्टकम् सम्पूर्णम् ओम् गङ्गम् गणपतेन्वोम् गङ्गम् गणपतेनवोम् गङ्गम् गणपतेन्मोऽम् गङ्गम् गणपतेन्वोम् गङ्गम् गणपतये नमः ॐ श्रीं ह्रीं क्लीम् ग्लोङ्गम् गणपतेन् वरवरद सर्वजनमेव शमानय स्वाहा लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु ఓం శాంతే శాంతే స్వస్తి ఈ గణపతి స్తోత్రాలను ఉదయం మధ్యాహ్నం సాయంత్రం రోజూ వింటూ ఉన్నట్టయితే ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది సర్వకార్య దిగ్విజయమవుతుంది కార్య విఘ్నం లేకుండా సర్వ కార్య దిగ్విజయంగా కలుగుతుంది సమస్త రోగాలు నశిస్తాయి శత్రు నశిస్తుంది సర్వకార్య జయసిద్ధి ఒకటేమిటి అన్ని కలుగుతాయి కాబట్టి తప్పకుండా ఈ యొక్క స్తోత్రాలను ఉదయం మధ్యాహ్నం సాయంత్రం విని ఐరాజు ఐశ్వర్యాభి